विष्णवे नमः आज गुरुवार तसेच वामन जयंतीच्या निमित्ताने आपण श्रवत करत आहोत वामन स्तोत्र शेवटपर्यंत नक्की श्रवण करा नमस्ते देवदेवेश सर्व्यापी जनादन सत्वान कारिणे नमस्ते बहुरूपाय रूपाय नमो नम सर्व रूपाय निर्गुणाय गुणात्मने नम नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्यशीलिने मङ्गलात्मने यस्यावताररूपाणि हर्जयन्ति मुनीश्वरः तमादिपुरुषं देवं नमामिष्टार्थसिद्धये यन्न जानन्ति श्रुतयो यन्न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तमै यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोति आत्मना सङ्गं तं वन्दे सङ्गवर्जितम् यत्पादाब्जलक्लिङ्गसेवारञ्जितममस्तका अवापो सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकं यजामि लोपि पापात्मा यन्नामुच्चारणादनु प्राप्तवान् परमं धावं तं वन्दे लोकसाक्षिणं अपि ये देवायन्माया पाशयन्त्रिताः न जानन्ति परं भावं तं वन्दे सर्वनायकम्